नियतिकृत नियम रहितां ह्लादैकमयीमनन्य परतन्त्रां नवरस रुचिरां निर्मितिमादधति भारती कवेर्जयति। पूर्वस्मिन् दिने अनुमानालंकारः प्रतिपादितः। साध्य साधनयोः वचनम यस्मिन् अलंकारे भवति सोऽलंकारः अनुमानम उच्यते। कवि प्रतिभोल्लासिता अनुमिति अनुमितीकरणम वा अनुमानम इति निष्कर्ष रूपेण पूर्वं प्रतिपादितम्। तस्य उदाहरणं यत्रैता लहरी चलाचल दृशः इति पद्यं दत्तम्। यत्र नायिकानाम् अग्रे विद्यमानं स्थानं पक्षः वर्तते, तस्मिन् नायिकाग्रस्थान रूपे पक्षे कामस्य धावनं साध्यं वर्तते। तत्र पक्षे साधनम् अपि वर्तते। काममार्गाणां कामबाणानां पतनं तत्र साधनम् अस्ति। तेन साधनं काममार्गण पतनं साधनम् अपि नायिकाग्र भागरूपे पक्षे वर्तते। तत्रैव कामधावन रूपं साध्यम् अपि वर्तते। एवं पक्षवृत्तिता मार्गन पतने अस्ति। एवं अनुमानालंकारस्य उदाहरणं दत्तम्। अद्य अवसरः वर्तते परिकरालंकारस्य। तत्र परिकरालंकारस्य लक्षणं वर्तते विशेषणैः यत् साकूतैः वुक्तिः परिकरस्तु सः। साकूतैः विशेषणैः या वुक्तिः वर्तते, तो वुक्तेः यत् भवनम् अस्ति तत्परिकरः वर्तते। अस्यां कारिकायां यत् इति पदम् अव्ययम् इति टीकाकाराः वदन्ति। तेन या उक्तिः अव्ययत्वात् अलिंगत्वेन यद इत्यत्र
न स्त्रीत्वं वर्तते। तो यद उक्ति ही या उक्ति ही अथवा यद इति अव्ययम यस्मिन् इति अर्थम बोधयति अधिकरण शक्ति प्रधानम इदं पदम तर्हि यत अर्थात यस्मिन् अलंकारे उक्ति भवति सा उक्ति सह परिकरः। तो सह परिकरः या उक्ति अथवा यत्र अलंकारे उक्ति कथनम सा सह परिकरः। तो सह इति परिकरः इति यह विधेयः वर्तते स पुल्लिंगः अस्ति तदनुसारेण यत्र सह इति प्रयुक्तम् सा परिकरः इत्यपि वक्तुं शक्यते सह परिकरः इत्यपि वक्तुं शक्यते। तर्हि प्रश्नः भवति कस्य उक्तिः। तर्हि वृत्तौ प्रतिपादितं वर्तते अर्थाद् विशेष्यस्य उक्तिः। विशेष्यस्य विशेष्यस्य वचनम प्रतिपादनम परिकरः अलंकारः अस्ति। तर्हि विशेष्यस्य वचनम कथं स्यात्। तर्हि उच्यते विशेषणैः विशेषणैः विशेष्यस्य उक्तिः। पुनः विशेषणानि कीदृशानि भवेयुः। तर्हि उच्यते साकूतैः। आकूतम् आकूतः अभिप्रायः। वक्तुः कवेः यः वर्तते अभिप्रायः तात्पर्यं तैः सह तेन सह आकूतेन सह यानि वर्तन्ते तैः साकूतैः साभिप्रायैः विशेषणैः विशेष्यस्य या उक्तिः स परिकरः इत्यर्थः भवति। विशेषणेषु अभिप्रायः भवेत् साभिप्रायत्वं विशेषणे भवेत्। विशेषणस्य प्रयोगः कंचित व्यंग्य विशेष रूपम अर्थम प्रतिपादयितुं कवेः तत्र अभिप्रायः भवेत्। कस्यापि व्यंग्य विशेषस्य प्रतिपादनस्य अभिप्रायः यः वर्तते तेनैव अभिप्रायेण प्रयुक्तानि यत्र विशेषणानि भवन्ति तस्साभिप्रायैः विशेषणैः या उक्तिः सः परिकरः नाम अलंकारः वर्तते। विशेषणेषु साभिप्रायत्वं किं वर्तते। अस्य फलितः अर्थः कः। तर्हि उच्यते
चमत्कारी व्यंग्य व्यंजकत्वम एव विशेषणानां साभिप्रायत्वम्। चमत्कारिणः व्यंग्यस्य व्यंजकत्वम्। तर्हि लक्षणं पर्यवसितं भवति साकूतैः चमत्कारी व्यंग्य व्यंजकैः विशेषणैः विशेष्यस्य प्रतिपादनं परिकरालंकारः अस्ति। पुनः सूक्ष्मरीत्या विचारयामः तर्हि इदमेव फलितं भवति प्रयुज्यमानेषु विशेषणेषु यत् साभिप्रायत्वं वर्तते। चमत्कारी व्यंग्य व्यंजकत्वं वर्तते स एव तदेव वस्तुतः परिकरः अस्ति। चमत्कारी व्यंग्य व्यंजन द्वारा विशेषणानि विशेष्यं तद्वारा विशेष्य द्वारा अन्यम अर्थम वा परिकुर्वन्ति उपकुर्वन्ति अत्र। अतएव रसगंगाधरे प्रोक्तम विशेषणानां साभिप्रायत्वं परिकरः वर्तते। साभिप्रायत्वं नाम किम तर्हि रसगंगाधरस्य पंक्तिः अस्ति प्रकृतार्थोपपादक चमत्कारी व्यंग्य व्यंजकत्वम्। प्रस्तुतः यः अर्थः वर्तते तस्य अर्थस्य उपपादकं यत् भवति व्यंग्यं, साधकं यत् भवति व्यंग्यं, तस्य व्यंजकत्वम् एव विशेषणगतं साभिप्रायत्वं वर्तते। तर्हि चमत्कारी व्यंग्य प्रकृतार्थोपपादक चमत्कारी व्यंग्य व्यंजक विशेषणैः सह यस्मिन् अलंकारे विशेष्यस्य उक्ति भवति स परिकरः एतन्नामकः अलंकारः भवति। परिकरोति प्रकृतम् अर्थम् उपकरोति इति परिकरः। इति परिकर शब्दस्य योगार्थः टीकाकारैः कथितः। तर्हि परिकरणं परिकरः, पुनः परिकर शब्दात् मत्वर्थीयः अच प्रत्ययः कर्तव्यः। अथवा एवं उक्तम यह प्रकृतार्थम उपकरोति स परिकरः अस्ति साभिप्राय शब्दः विशेषण रूपः। स साभिप्राय विशेषण रूपः शब्दः अस्मिन् वर्तते अलंकारे इति सोऽलंकारः परिकरः
एवं परिकर शब्दात उपकारक बोधकात परिकर शब्दात पुनः अर्ष आदित्वे न मत्वर्थीयः अच प्रत्ययः। अत्र परि उपसर्गः क्री धातुश्च अस्ति तर्हि परिष्करणं परिष्करः परिष्कारः इति वत् अत्र सुट आगमः भवेत् किन्तु स न जातः। संपरिभ्याम करोतौ भूषणे इति हि सूत्रं वर्तते। यत्र भूषणार्थता वर्तते अलंकरण रूपः अर्थः विवक्षितः भवति तत्रैव सम इति उपसर्गात् परि इति उपसर्गात् परस्य क्री धातोः सुट आगमः भवति। अत्र तु उपकार रूपः अर्थः उपकारकत्वं विवक्षितम् अतः अत्र सुट न जातः। तर्हि परिकर शब्दस्य अर्थः निष्पन्नः। यह प्रस्तुतम् अर्थं परिकरोति उपकरोति स परिकरः वर्तते। स परिकर शब्देन बोध्यः कः वर्तते तर्हि अस्ति साभिप्राय शब्दः। साभिप्राय शब्दः चमत्कारी व्यंग्य व्यंजकः शब्दः। स शब्दः कीदृशः विशेषण रूपः शब्दः अस्ति। सविशेषण रूपः तादृशः शब्दः यस्मिन् अलंकारे भवति। सोऽलंकारः अपि परिकरः उच्यते। अस्मिन् परिकरस्य काव्यप्रकाशस्थे लक्षणे विशेषणैः इति यत् पदं वर्तते तत् विशेषणैः इति पदम् अत्र उपलक्षणं वर्तते विशेष्यस्यापि। तेन साभिप्राय साकूतैः विशेषणैः या उक्तिः सह परिकरस्तु भवति एव किन्तु साकूतैः विशेष्यैः अपि यत्र उक्तिः भवति चमत्कारी व्यंग्य व्यंजकैः विशेष्यैः अपि चमत्कारी व्यंग्य व्यंजकस्य विशेष्यस्यापि यत्र उक्तिः भवति तत्रापि परिकरनामकः एव अलंकारः भवति इति टीकाकाराः वदन्ति। विशेषणैः इति पदं विशेष्यस्यापि उपलक्षणं वर्तते। एवं यस्मिन् अलंकारे साभिप्रायः चमत्कारी व्यंग्य व्यंजकः विशेषण शब्दः भवति अथवा चमत्कारी व्यंग्य व्यंजकः विशेष्य शब्दः भवति सः एवं उभयं परिकरालंकारः। विशेषणैः इति पदस्य विशेष्योपलक्षकत्वं
यदि स्वीक्रियते तदा चंद्रालोकादौ कुवलयानंदादौ च उक्तः वर्तते यः परिकरांकुर नामकः अलंकारः स पृथक् रूपेण स्वीकरणीयः न भवति। परिकरांकुरालंकारस्य अस्मिन् परिकरालंकारे एव अंतर्भावः भवति। कुवलयानंदादौ साभिप्रायस्य चमत्कारी व्यंग्य व्यंजकस्य विशेष्यस्य उक्तौ परिकरांकुर नामकः अलंकारः स्वीकृतः सोऽपि अलंकारः अस्मिन्नेव परिकरालंकारे प्रविशति। एवं टीकाकाराणाम् आशयं मूलस्य आशयं च गृहीत्वा यदि वक्तुं शक्यते तर्हि अति निष्कृष्ट रूपेण कथयामः। विशेषणानां विशेष्यस्य वा चमत्कारी व्यंग्य व्यंजकत्व रूपम यत् साभिप्रायत्वं सपरिकरालंकारः। इदानीं मूलानुसारेण पूर्वं विशेषणानां साभिप्रायत्व रूपः यः वर्तते परिकरः तस्योदाहरणं द्रष्टव्यम्। तदनन्तरं साभिप्राय विशेष्यकः यः परिकरः भवति तस्य उदाहरणं प्रतिपादयिष्यते। वृत्तौ वर्तते अर्थाद् विशेष्यस्य विशेष साकूतैः विशेषणैः कस्य उक्तिः त विशेष्यस्य उक्तिः इत्यर्थः कृतः। उदाहरणं दीयते महोजसो मानधनाधनार्चिताः धनुर्भृतः संयतिलब्धकीर्तयः न संहताः तस्य न भेदवृत्तयः प्रियाणि वाञ्छन्त्यशुभिः समीहितुम्। इदं पद्यं किरातार्जुनीये महाकाव्ये प्रथम सर्गे अस्ति। अत्र गुप्तचरः यः वनीचरः यः युधिष्ठिरेण वने निवसता द्वैतवने निवसता युधिष्ठिरेण यः वनीचरः दुर्योधनस्य शासन पद्धतिं ज्ञातुं नियुक्तः स प्रत्यावर्तत स एव वनेचरः गुप्तचरः दुर्योधनस्य विषये युधिष्ठिरं प्रति कथयति। वाञ्छन्ति इच्छन्ति समीहितुम् इच्छन्ति सम्यक् रूपेण इह चेष्टायां चेष्टितुम् इच्छन्ति। किम चेष्टितुं किम साधयितुम् इच्छन्ति त प्रियाणि साधयितुम् इच्छन्ति। कस्य तस्य दुर्योधनस्य प्रियाणि साधयितुम् इच्छन्ति। के तर्हि उच्यते
धनुर्भृतः। धनुर्भृतः धनुंसि बिभ्रति इति धनुर्भृतः धनुर्धारिणः ये सन्ति शूराः। तो धनुर्भृतः तस्य दुर्योधनस्य प्रियानि कर्तुम् इच्छन्ति, तस्य हितं साधयितुम् इच्छन्ति। कथं? तो अशुभिः अपि प्राणैः अपि धनुर्धारिणः दुर्योधनस्य हितसाधनाय स्वप्राणान् अपि समर्पयितुम् इच्छन्ति इति मुख्यः वाक्यार्थः वर्तते। तत्र कीदृशः धनुर्भृतः धानुष्काः सन्ति, धनुर्विद्या निपुणाः सन्ति, तत्तेषां धनुर्भृतां विशेषणानि दीयन्ते। महौजसः महत् वर्तते, ओजः बलम येषां ते महौजसः अथवा महान्ति ओजांसि येषां ते महौजसः। महत् ओजः यस्य स महौजाः, महोजाः महोजसो महोजसः। तो महौजसः ते सन्ति अर्थात महद बलम तेषु धनुर्भृत्सु वर्तते। महोजसः इति विशेषण पदम धनुर्भृदिति विशेष्य पदबोध्ये धानुष्के शूरे महद बलम प्रतिपादयति इति विशेषणम। तो महद बलम यत्र भवति स अन्यैः पराजेतुं न शक्यते। तो महोजसः इति विशेषणेन महद बलम यत धनुर्भृत्सु ज्ञायते तेन महाबलरूपेण अर्थेन धनुर्भृत्सु परैः शत्रुभिः अनभिभवनीयत्वम् अपराजेयत्वं प्रतीयते। ते धनुर्धारिणः अपराजेयाः सन्ति यस्मात् कारणात् तेषु महद्बलं वर्तते। अपराजेयत्व रूप धर्मस्य बोधनाय महोजसः इति विशेषण पदं प्रयुक्तम्। एवं महोजसः इति विशेषणवाचके परानभिभवनीयत्व रूप व्यंग्यार्थ बोधकत्वं वर्तते। अपराजेयत्व रूप व्यंग्यार्थ व्यंजकत्वं व्यंजनया बोधकत्वं महोजः इति विशेषण पदे अस्ति। पुनः कीदृशाः धनुर्भृतः तद्धनार्चिताः। धनैः ते
धनुर्धारिणः सम्मानिताः सन्ति तर्हि धनैः पूजिताः सन्ति। तो धनैः यः पूजितः भवति, धन दानेन यः सम्मानितः भवति, स उपकृतः भवति। तद्धनार्चिताः इति विशेषण पदेन धनार्चन कर्मत्वं यत् धनुर्भृत्सु बोध्यते तेन धनार्चन कर्मत्वेन उपकृतत्वं बोध्यते। एते शूराः उपकृताः सन्ति। तो ये उपकृताः सन्ति ते उपकारकस्य हितानि प्राणार्पणैः अपि चिकीर्षन्ति, कर्तुम् इच्छन्ति। एवं धनार्चिता इति विशेषण पदे साभिप्रायत्वं वर्तते। तत्साभिप्रायत्वं किं वर्तते? उपकृतत्वरूप व्यंग्य व्यंजकत्वम् अस्ति। पुनः इतः पूर्वमेव एकं विशेषणं वर्तते, मानधनाः। ते धनुर्भृतः मानिनः सन्ति। मानः एव सम्मानः एव धनं येषां वर्तते। तेन मानधनत्वेन मानप्रियत्वेन धनुर्भृत्सु ज्ञायते यत् एते मानभंगभीरवः सन्ति। मानभंगभीरुत्वं येषु वर्तते, न तु शत्रुभीरुत्वं वर्तते। शत्रुभ्यः भीरुत्वं येषु नास्ति। तो मानभंग भीरुत्व रूपम यत् व्यंग्यम तद व्यंजकत्वं मानधना इति विशेषणे अस्ति। साभिप्रायत्वं वर्तते। अतएव ते राजनीतिकुशलेन दुर्योधनेन सम्मानिताः सन्ति, धनेन पूजिताः सन्ति, उपकृताः सन्ति। अतः कदाचित् स्वप्नेऽपि ते दुर्योधनस्य हितम् अहितं न वाञ्छन्ति, हितमेव स्वप्नेऽपि चिकीर्षन्ति। पुनः संयति लब्ध कीर्तयः। संयति युद्धे लब्धा कीर्तिः यैः ते, अथवा लब्धाः अनेकाः कीर्तयः यैः ते। अनेकेषु युद्धेषु एते कीर्तिः प्राप्तवन्तः। सर्वत्र युद्धे जयः एव प्राप्तः। अतएव कीर्तिः येषां धनुर्धराणां प्रतिसमरं जाता।
यदा सर्वेषु युद्धेषु सर्वेषु कार्येषु सफलता लभ्यते तदा तत्कार्यकरणे पुनः पुनः औत्सुक्यं भवति। तो एते युद्धे कीर्तिः लब्धवन्तः तेन युद्धं प्रति औत्सुक्यं युद्धौत्सुक्यम् एषु धानुष्केषु व्यञ्जनया प्रतीयते। तत्संयति लब्ध कीर्तयः इति विशेषणे कीर्ति लाभ रूपार्थ ज्ञान द्वारा व्यंजनया युद्धं प्रति उत्सुकता प्रतीयते। एते युद्धाय आतुराः सन्ति आदेश मात्रम् अपेक्षते दुर्योधनस्य। एते युद्धे स्वप्राणान् होतुम् उद्यताः सन्ति। एवं युद्धोत्सुक्य रूप व्यंग्य व्यंजकत्वं लब्ध कीर्तयः इति विशेषणे वर्तते। एवं ते कीदृशाः सन्ति न संहताः परस्परं संहताः न सन्ति शत्रुभिः ते उपजप्ताः पृथक्कृताः न सन्ति। यदि सैनिकानां शूराणां परस्पर संहतिः भवति तदा कदाचन विद्रोहः अपि कर्तुं शक्यते, स्वामिनः द्रोहः अपि। किन्तु ते तत्र संहताः न सन्ति। तेषु प्रत्येकं दुर्योधनस्यैव हितं वाञ्छन्ति, न तु परस्पर संबद्धाः सन्ति। ते हि दुर्योधनं प्रति अंगभूताः। अंगानां परस्परं संबंधः न भवति, अर्थात विशेष विशेषण भाव रूपः संबंधः न भवति। गुणानां च परार्थत्वात् असंबंधः समत्वात्। यतो हि गुणत्वं परहित साधनत्वं समानम् एव तत्र भवति। अतः तेषु पुनः उपकार्योपकार कारक भावः नास्ति। एवं भेद न भेद वृत्तयः ते सन्ति। तेषां मतिः दुर्योधन हित साधने परस्पर भिन्ना नास्ति। यदि दुर्योधनः वदति युधिष्ठिरः पराजेयः, तर्हि दुर्योधनस्य अस्मिन् कार्ये तेषां परस्परः भेदः न भवति। यत् इदं न कर्तव्यम् अथवा कर्तव्यं झटिति एव तत्परास्ते भवन्ति। तो परस्परम् एकमतित्वं ते प्राप्ताः सन्ति। अनेन द्योत्यते एक प्रयोजनापेक्षिणः एते सन्ति। दुर्योधनस्य कृते यत् प्रयोजनं वर्तते तदेव प्रयोजनं साधयितुम् एते अभिलषन्ति।
इत्थम एक प्रयोजनापेक्षित्व एक प्रयोजनापेक्षारूपम व्यंग्यम यत वर्तते तस्य व्यंजकत्वं भेदवृत्तयः इति विशेषणे अस्ति। भेदः वर्तते वृत्तिः येषां ते भेदवृत्तयः अथवा भेदे वृत्तिः येषां ते भेदवृत्तयः भेदः वर्तते व्यापारः येषां ते भेदवृत्तयः इति समानाधिकरण बहुव्रीहि एव सम्यक् अस्ति। ईदृशाः ये शूराः सन्ति धानुष्काः ते प्राणैः अपि दुर्योधनस्य हितं वाञ्छन्ति। अत्र धनुर्भृतपदबोध्याः विशेष्य भूताः ये सन्ति यत्र धानुष्काः तेषाम् एतानि विशेषणानि यानि दत्तानि महोजस्त्वं धनार्चितत्वं संयतिलब्धकीर्तित्वं असंहतत्वम् अभेदवृत्तित्वं च एतानि यानि विशेषणानि सन्ति तानि सर्वाणि अजेयत्वादीन व्यंग्यार्थान् बोधयितुम् एव कविना प्रयुक्तानि। धनुर्भृत्सु अजेयत्वादयः धर्माः कवेः अभिप्रायस्य कवेः विवक्षायाः विषयाः सन्ति। एतेषु व्यंग्यार्थेषु अजेयत्वादिषु कवेः विवक्षा अभिप्रायः विषयता संबंधेन तत्र तिष्ठति। तो एतद् व्यंग्य धर्म बोधनाय एतानि विशेषणानि प्रयुक्तानि। एवं साभिप्रायैः विशेषणैः अत्र धनुर्भृत रूपस्य विशेष्यस्य उक्तिः वर्तते। एतानि अजेयत्वादीनि व्यंग्यानि यानि वस्तूनि धनुर्भृत्सु सन्ति तैः मुख्य वाक्यार्थस्य उपकारः क्रियते। मुख्यः वाक्यार्थः वर्तते दुर्योधनस्य हितसाधनेच्छाया हितसाधनम्। तो दुर्योधन हितसाधनम् एतानि व्यंग्यभूतानि विशेषणानि उपकुर्वन्ति। प्रकृतं वाक्यार्थं दुर्योधन हितसाधन रूपं वाक्यार्थं यत् प्रकृतं वर्तते प्रकृतं वाक्यार्थं एतानि व्यंग्य वस्तूनि साधयन्ति। अन्यथा केवलैः धनुर्भृद्भिः हितसाधनस्य कथनम् अत्र न संगच्छते। यदि धनुर्भृत्सु एतावन्तः गुणाः न भवेयुः महोजस्त्वादयः न भवेयुः तदा तत्र अपराजेयत्वादयः अपि धर्माः न भवेयुः। तब प्रकृतः यः अर्थः वर्तते प्रधान वाक्यार्थः यः वर्तते दुर्योधन हित साधनम तस्य उपपादकानि यानि अजेयत्वादीनि सन्ति धनुर्भृत्सु
तेषाम् अजेयत्वादीनां प्रतिपादनाय व्यञ्जनया बोधनाय महोजसः मानधनाः इत्यादीनां विशेषणानां प्रयोगः अत्र कविना कृतः। इत्थं साभिप्रायैः विशेषणैः विशेष्यस्य अत्र उक्तिः वर्तते। विशेषणानाम् अजेयत्वादि प्रकृतोपपादक व्यंग्य व्यंजकत्व रूपं साभिप्रायत्वम् अस्ति। अतः परिकरः अलङ्कारः। एतानि विशेषणानि समुचित व्यंग्य व्यंजन द्वारा दुर्योधन हित साधन रूपम अर्थम उपकुर्वन्ति। अजेयत्वादि गुणाभावे हित साधनम दुर्योधनस्य न सिद्ध्यति। राजनीति विज्ञान कौशलम अपि तत्र न सिद्ध्यति। एवमेव यत्र साभिप्रायस्य विशेष्यस्यापि उक्तिः परिकरः अलङ्कारः भवति। यत्र परिकराङ्कुरनामकः अलङ्कारः तैः स्वीकृतः। कुवलयानन्दादि लेखकैः स्वीकृतः। तस्य उदाहरणं दीयते। चतुर्णां पुरुषार्थानां दाता देवः चतुर्भुजः। चतुर्भुज पद बोध्ये भगवती विष्णु धर्मार्थ काम मोक्ष रूप पुरुषार्थ चतुष्टय दातृत्वं वर्तते। तो भगवती विष्णु चतुर्णामेव दातृत्वं कथं वर्तते इति आकांक्षा भवति। अस्याः आकांक्षायाः निवृत्तिः भवति यतः स चतुर्भुजः वर्तते। तो चत्वारः भुजाः चतुर्भुज शब्देन चतुर्भुजः इति यः शब्दः स विशेषण बोधकः विष्णुपर्यायः। तेन विशेष्य तो अत्र चतुर्भुज शब्दः एव साभिप्रायः अस्ति। चतुर्भुज शब्दस्य प्रयोगः भगवती पुरुषार्थ चतुष्टय दाने यत् वर्तते औचित्यं तदौचित्यस्य बोधनाय चतुर्भुज शब्दः विशेष्यवाचकः प्रयुक्तः न तु अन्यः जनार्दनः विष्णुः इत्यादि। चतुर्णां पुरुषार्थानां दाता देवो जनार्दनः। तो जनार्दन इति कथनेन पुरुषार्थ चतुष्टय दातृत्वस्य औचित्यं न गम्यते। अतः अत्र विशेष्ये चतुर्भुज पद बोध्ये विशेष्ये भगवती भुज चतुष्टय योगस्य ज्ञानेन चतुर्विध पुरुषार्थ दातृत्वस्य औचित्यं गम्यते। चतुर्विध पुरुषार्थ दानम् अत्र प्रधानं वाक्यार्थः। तस्य स एव प्रकृतः वाक्यार्थः। तस्य एव उत्पादकः वर्तते
नाम भुजानाम भगवती योगः दीयते हस्तेनैव। तो यस्य द्वौ हस्तौ तत्र पदार्थद्वयदाने कौशलम यत्र तु चत्वारः हस्ताः तत्र चतुर्णां पदार्थानां दाने योग्यता तु अस्त्येव, अन्यथा तस्य नाम व्यर्थम भवेत्। अतः अत्र परिकर नामकः अन्यः अलङ्कारः न स्वीकर्तव्यः इति टीकाकाराणां वचनं वर्तते। अन्ते मम्मटः कथयति एकः अपुष्टार्थत्वनामकः दोषः भवति, येन अर्थेन कस्यचित् अर्थान्तरस्य पुष्टिः न भवति। तत्र अपुष्टार्थत्वनामकः दोषः भवति। यथा केनचित् उच्यते अति विस्तीर्णे गगने भगवान भास्करः उदेति। अत्र अति विस्तीर्णत्वम् अति विस्तारः यः वर्तते गगनस्य विशेषणम्, अनेन विशेषणेन गगन रूप विशेष्य पदार्थस्य पुष्टिः न भवति। अर्थात गगन रूपे विशेष्य पदार्थे कस्यचित् विशिष्टस्य व्यङ्ग्यस्य प्रतीति न भवति। अति विस्तीर्ण, अति वितत इत्यादयः शब्दाः यदि नापि प्रयुज्येरन् तदापि गगने इति कथने नैव विस्तार रूपः तत्र अर्थः वर्तते। गगनात् हि न कश्चन विस्तीर्णः। अतः अति वितत गगन सरणि प्रसरण परिमुक्त विश्रमानन्दः मरुदुल्लासित सौरभ कमलाकर हासकृत रविः जयति। अस्मिन् श्लोके अति वितत गगन, अत्र अति विततत्वं यद् विशेषणं वर्तते तेन विशेषणेन गगन रूपस्य विशेष्यस्य पुष्टिः न भवति। एतेन सिद्धं यत् विशेषणं साभिप्रायमेव प्रयोजनीयं साभिप्रायत्व विशेषण प्रयोगः यः वर्तते स वर्तते अपुष्टार्थत्व दोषाभावः। तो यह दोषाभावः भवति स अलंकारः न भवति। दोषाभावः न अलंकारः। कस्मिंश्चित् पुरुषे काणत्वनामकः दोषः वर्तते, स दोषः तो काणत्वाभावः यः वर्तते स काणत्वाभावः तत्र अलंकारः नास्ति। यदि अधिकः लाभः भवति तदैव शोभनत्वं। कस्यचित् शतं रूप्यकं कस्मैचित् दत्तं वर्तते, शतमेव पुनः आगतं तो शतस्य पूर्वं हानिः आसीत् तर्हि दोषः आसीत्, किन्तु शतं यदा लब्धं तर्हि शतहानिः या आसीत् तस्याः अभावः जातः।
तर्हि एतेनैव पुष्टार्थत्व दोषेनैव सिद्धः भवति यत् साभिप्रायः विशेषण पदार्थः प्रयोज्यः येन विशेष्ये कश्चन विशेषस्य व्यंग्य विशेषस्य वा प्रतीतिः स्यात्। अतः अपुष्टार्थत्वं दोषाभावः एव वर्तते परिकरः न तु अयम् अलंकार पदवीम् आरोहति। तर्हि कथं परिकरस्य अलंकारत्वम् इति पूर्वपक्षः उत्थापितः। पुनः समाहितं यत् एकस्य साभिप्राय विशेषणस्य प्रयोगे अपुष्टार्थत्व दोषस्य अभावः भवति, किंतु बहूनां साभिप्राय विशेषणानां प्रयोगे तु न केवलं दोषाभावः भवति अपितु तत्र चमत्कारः भवति। अतः एकस्यैव विशेषणस्य कृते बहूनां साभिप्राय विशेषणानां प्रयोगे परिकरस्य अलंकारत्वं न तु एकस्य साभिप्राय विशेषणस्य प्रयोगे इति मम्मटस्य आशयः। तो एक निष्ठत्वेन एक विशेष्य निष्ठत्वेन बहूनां साभिप्राय विशेषणानां प्रयोगे वैचित्र्यं भवति, चमत्कृतिः भवति। अतः चमत्कृतिः एव अलंकारत्वस्य प्रयोजिका मन्यते। अतः अलंकारत्वं स्वीक्रियते। एकस्य विशेषणस्य प्रयोगे तु अपुष्टार्थत्व दोषाभावः यदि स्वीकरणीयः तर्हि स्वीक्रियताम्। तदेव उच्यते वृत्तौ अग्रे यद्यपि अपुष्टार्थस्य दोषताभिधानात् तन्निराकरणेन तस्य अपुष्टार्थत्वस्य निराकरणेन पुष्टार्थ स्वीकारः कृतः। अतः साभिप्राय विशेषण प्रयोगः दोषाभाव रूपः वर्तते, न अलंकार रूपः। तथापि एक निष्ठत्वेन एक विशेष्यगतत्वेन बहूनां विशेषणानाम् एव उपन्यासे बहूनाम् एव विशेषणानाम् उपन्यासे वैचित्र्यं भवति इति अलंकार मध्ये परिकरः अपि गणितः इति काव्य प्रकाशकारस्य मतं वर्तते। किंतु अन्ये टीकाकाराः रसगंगाधरकार प्रभृतयः कथयन्ति नहीं, यत्र विशेष्य पदार्थः कस्यचित् कार्यस्य करणे स्वयं समर्थः, विशेषणस्य यत्र विशिष्टधर्मस्य यत्र आकांक्षा न भवति तत्र एकः अपि यदि साभिप्रायः विशेषण पदार्थः प्रयुज्यते, साभिप्रायं विशेषण पदं प्रयुज्यते, तदा तत्रापि अलंकारता भवति। अतः एकनिष्ठत्वेन बहूनामेव प्रयोगे परिकरालंकारत्वम् इति न स्वीकरणीयम्। तत्र एकम् उदाहरणं प्रदत्तं वर्तते। सुधांशु कलितोत्तंसः तापं हरतु वः शिवः, शिवः वः तापं हरतु। तो शिवे तु त्रिविध ताप हर्तृत्वं स्वतः एव सिद्धम्। अत्र शिवः तापं हरतु इति विशेष्यवाचकस्यैव पदस्य प्रयोगः पर्याप्तः।
किंतु तत्र सुधांशु कलितोत्तंसः मने चंद्रः यस्य मस्तके वर्तते स शिवः पातु तापं हरतु। तर्हि अनेन विशेषणेन चंद्र संयोगः शिवे प्रतीयते। तच्चंद्र संयोगेन तत्र शैत्यहरण योग्यता सत्यहरण योग्यतापि तत्र प्रतीयते व्यज्यते। अतः सुधांशु कलितोत्तंसः इति एकस्यापि विशेषणस्य शिवरूपे विशेष्ये तापहरण योग्यतायाः द्योतनाय यह प्रयोगः वर्तते तत्रापि परिकरालंकारः एकनिष्ठत्वेन एक विशेषण प्रयोगेपि परिकरालंकारः भवति इत्यादौ एक विशेषण प्रयोगेपि स्वीकार्यम्। सुधांशु कलितोत्तंसः तापं हरतु वः शिवः इत्यादौ सुधांशु कलितोत्तंसः इति विशेषणस्य अभावेपि तापहरण सामर्थ्यस्य स्वयमेव शिवे सिद्धिः अस्ति। पुनः सुधांशु कलितोत्तंस इति कथनेन सामर्थ्यातिशयः तत्र द्योत्यते। अतः सामर्थ्यातिशय रूप व्यंग्यार्थ द्योतनाय अत्र एक विशेषण प्रयोगः वर्तते। अत्रापि परिकरत्वं स्वीकरणीयम्। एवं परिकरालंकारः यः काव्यप्रकाशे वर्तते तस्य अयमेव निष्कर्षः अद्य इति उक्त्वा विरम्यते।